दशकं 52 अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमपि वीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमनः स परोक्षभावं निन्येद वत्सगगणान् प्रवितत्य मायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आनेतु कामैव दातृमतानुवर्ते त्वं सामि भुक्तकवलो गतवांस्तदानीं भुक्तां स्थिरोदितसरोजभवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरली गवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्यगवलादिमयं दधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतिं वनिताश्च गावः एवं प्रतिक्षणविजृम्भितहर्षभारनिःशेष गोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महायुवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशप्रतिनवान् मकुटाङ्गदादि पूषां चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगिव्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूवित तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति धातरिधामया ते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।